मास्तु मा विद्विषावहै। ओम शांति शांति शांतिः। नमः सर्वेभ्यः। अस्माकं वाको वाक्य सदोनुग्रह भाषणमालायाम् अस्याम् अद्य त्रयोदशमिदं व्याख्यानम्। अस्मिन् व्याख्याने महता सौभाग्येन समुपस्थिताः सन्ति डॉक्टर रामचंद्र महोदयाः। एते विश्वविद्यालय महाविद्यालये कुरुक्षेत्र विश्वविद्यालयान्तर्गते अत्र संस्कृताचार्य स्वरूपेण पाठयन्तः सन्ति। महोदयानां हार्दम् अभिनन्दनम् अस्माभिः क्रियते। पुनश्च येऽपि अत्र प्रतिभागिनः ये समुपस्थिताः सन्ति साक्षात् स्वरूपेण पुनः च यूट्यूब लाइव माध्यमेन अपि ये सन्ति तेषां सर्वेषां हार्दं स्वागतम् अभिनन्दनम्। सर्वादौ मया विनिवेद्यन्ते डॉक्टर सुरेंद्र मोहन मिश्र महाभागाः यत्ते कृपया अस्माकम् अद्यतन वक्तॄणां तावद् परिचयं स्तुवन्तु इति, पुनः येऽपि अत्र समुपस्थिताः तेषां वाचिकम् अभिनन्दनं विदधातुमपि अहं निवेदयामि। डॉक्टर सुरेंद्र मोहन मिश्र महाभागान्। ओम। यां ऋषयो मन्त्रितो मनीषिणो नैच्छन् देवाः तपसा श्रमेण तां देवीं वाचं हविषा यजामहे सा नो दधातु सुकृतस्य लोके। ओं नमो महद्भ्यः, नमो गुरुभ्यः, नमो विद्वद्भ्यः, नमः सर्वेभ्यः। संयोगतः प्रमोदस्थानमिदं यदद्य भट्टाचार्य संस्कृत शोध परिषदः वाको वाक्य सदः अनुग्रह व्याख्यानमालायां डॉक्टर रामचंद्र शास्त्रिणः अध्यक्षाः संस्कृत विभागस्य विश्वविद्यालय महाविद्यालये ते समुपस्थिताः स्वल्पकालसूचनया एव अस्माकम् अनुरोधं पुरस्कृत्य ते अस्मिन् सामान्ये अथ च विशिष्ट विषये भाष्यकारोक्तिम् अवलम्ब्य ज्ञाने धर्म उत प्रयोगे इति या अभियुक्तोक्तिः तूर्णिकारस्य तस्य साम्प्रतकाले किं नाम प्रासंगिकत्वं प्रयोगः भवति। ज्ञानं च क्रिया च इति अस्माकं भगवद्गीतापि वदति चतुर्थे अध्याये यस्य सर्वे समारम्भाः कामसङ्कल्पं तमाहुः पंडितं बुधाः। क्रिया कृते ज्ञानम् अपेक्षितं। ज्ञाने सति क्रिया विनिवर्तेत, क्रिया विनिर्वर्तेत इति ज्ञानस्य प्रामुख्यं। ज्ञानं क्रियां जनयति। मीमांसा सरणिरपि एषा। सैव सरणि तावत् व्याकरणशास्त्रस्यापि शब्दराशेः ऋषभस्य ज्ञानेन अपि च प्रयोगेण धर्मः उत्पद्यते। स च धर्मः अस्मान् योजयति कल्याणेन। कल्याणम् ऐहिकं भवति, आमुष्मिकं भवति, अपि च मोक्षजन्यं भवति। एवं त्रिविधेन कल्याणेन अस्माकं शास्त्राणि यानि योजयन्ति सन्ति शब्दः शब्दः वैदिकः लौकिकश्चेति उभयथा परामृष्टः भाष्ये पस्पशावतरणे
तर्हि दिल्ली विश्वविद्यालयतः स्वकीयं शोधकार्यं कृतवन्तः। अपि च नाना वैदिकशास्त्रेषु डॉक्टर रामचंद्र महोदयाः अस्मिन् विषये तत्र सर्वेषां दृष्टिं तावत् विधास्यन्ति। कथम् अयं विषयः तत्र चूर्णिकारस्य मुनिफणिना किं तावत् उद्देश्यं, यतोहि महाभाष्ये यथा विवरणं नियमः भवति, स्ववाक्यं यदुच्यते सूत्ररूपेण भाष्यकारेपि पुनः स्ववाक्यं विस्तरेण भवति। वाक्यम् उक्त्वा पुनः तदनुसारे बहुभिः वाक्यैः एतत् परिगृह्यति भाष्यकारः। तत् प्रयोगे किं नाम ज्ञानं, किं नाम धर्मः, किं नाम प्रयोगः, तस्य च आधुनिककाले भाष्यकारोक्तवचनस्य किं नाम सार्थकत्वं, प्रासंगिकत्वं, कंटेम्पररी रिलेवेन्स् अस्या उक्तेः इति विषये इदानीं डॉक्टर रामचंद्र महोदयाः निवेद्यन्ते। अत्र ये केपि समुपस्थिताः तत्र NCERT-तः प्रोफेसर जतीन्द्र मोहन मिश्रः, तत्र नोएडातः श्रीमन्त अतुल त्रिपाठी महोदयाः, मरीशस्तः श्रीमत्यः मालती औक्ले महोदयाः, विद्युल्लता महांती, डॉक्टर अंग्रेज सिंह अस्माकं B.Ed महाविद्यालये, डॉक्टर पीयूष पांडे, डॉक्टर अनीता जैन, डॉक्टर वेद प्रकाश मिश्रः NCERT-तः, फ्री बर्ड नाम्ना कोऽपि सज्जनः वर्तते, हेमलता रानी, नीलम गौड़, प्रोफेसर संजीव कुमारः, पुनीत शर्मा, सत्यनारायण वशिष्ठः, शैलेन्द्र सिंह, दयारामः, आकाशः, एते सर्वेपि अन्ये येपि तत्र रविदत्तः शर्मा संयोजकः अस्य कार्यक्रमस्य, पुनः ये तत्र यूट्यूब अन्ते युक्ताः सन्ति, तेषां समेषामपि वयं हार्दं तत्र कार्तज्ञं निवेदयामः। यतोहि श्रोतॄन् अपेक्षैव कश्चन वक्ता विवृणोति, तर्हि श्रोतॄणां यश्च मनः, यश्च भावः, या च जिज्ञासा कदाचित् अज्ञातरूपेण तद् वक्तृमनः प्रभावयति, वक्तुः विवक्षां प्रभावयति इति मनस्तत्त्वविदः वदन्ति। तर्हि डॉक्टर रामचंद्र महोदयाः इदानीं प्रार्थ्यन्ते, ते स्वकीयं वक्तव्यं प्रदानं रविदत्तः अग्रिमकार्यं पश्यति। ओम। इदानीम् अहं निवेदयामि डॉक्टर रामचंद्र महोदयं यत्ते अत्र कृपया स्ववचोभिः ज्ञाने धर्म उत प्रयोगे इति विषयम् अधिकृत्य कृपया अस्माकं ज्ञानवर्धनं कुर्वन्तु, अस्मान् स्ववचोभिः आप्लावयन्तु तावत्। ओम। ओम। ध्वनिः स्फुटं श्रूयते वा? आं महोदय, श्रूयते। आम्। अज्ञानान्धस्य लोकस्य ज्ञानाञ्जनशलाकया चक्षुरुन्मीलितं येन तस्मै पाणिनये नमः। ओम शान्तिः शान्तिः शान्तिः। ओम। अद्य खलु मम कृते अत्यन्तम् आनन्दस्य विषयः
यदहं महाभाष्यस्य अत्यंत महत्वपूर्ण संदर्भे किंचित व्याचिख्यासुरस्मि विवक्सुर्वास्मि। ह्यः रात्रावेव तत्र भवताम् आचार्यचरणानां विद्यया वित्तानां नानाशास्त्रेषु कृतभूरिपरिश्रमाणां दूरभासः आगतः आसीत्। तैरहं निर्दिष्टः यत् अस्मिन् विषये किञ्चित् वक्तव्यं भवेत्। तर्हि आज्ञः गुरूणाम् अविचारणीया इत्येव मम मनसि विख्यातमासीत्। अद्य खलु अत्यन्तं पावनं पर्व अपि वर्तते, सोमवती अमावास्या। प्रातः समये यदा अहं चिन्तितवान् आसं तर्हि मया विचारितम् अद्य कथं सुपुण्यदिवसे वयं सौभाग्य अवसरः मयि न्यस्ति। तर्हि वयं तावत् चिन्तयामः यत् महाभाष्यस्य प्रसङ्गोऽयं कं विशेषविषयम् अभिलक्ष्य निर्दिष्टः। वस्तुतः अत्र अहम् एतत् न अनुमातुं शक्नोमि यत् कियन्तः जनाः अस्मिन् विषये विदितव्याः सन्ति, कियन्तः न जानन्ति। तथापि एकं सामान्यं विषयम् अभिलक्ष्य यत् समेषां परिचयः भवेत् तादृशरीत्या अत्र किञ्चित् वक्तुं यते। महाभाष्यस्य योऽयम् आरम्भः अस्ति तत्र एतत् वेदितव्यं यत् प्रायशः 84 आह्निकाः महाभाष्ये सन्ति। आह्निकं नाम अह्ना निर्वृत्तम्। एकस्मिन्नेव दिवसे यत् पाठयितुं शक्यं, पठितुं वा शक्यम् इति अर्थः। साम्प्रतिकसमये तु एतत् चिन्तयितुमपि न शक्यते यत् आह्निकं नाम कथं वा कृतम् आसीत्। किं जनाः एकस्मिन् दिवसे पठितुं शक्नुवन्ति अथवा एकस्मिन् दिवसे चित्तं यत्किमपि भवेत्, परम् एतत् अस्ति यत् आह्निकम् इति अर्थः। तर्हि एकेन सम्भवति यत् महर्षिः तथा अपेक्षितं स्यात् यत् अस्य अध्ययनं विशेषरूपेण करणीयम्। तत्रापि महाभाष्यं प्रथमम् आह्निकं यद् वर्तते तस्य नाम अस्ति पस्पशाह्निकम्। पस्पश् इति विशेषसन्दर्भः। व्याकरणं यदा वयं कथयामः तर्हि व्याकरणं प्रायशः सर्वासु भाषासु भवति, परं व्याकरणं नाम यदा संस्कृते वयं चिन्तयामः तस्य विशिष्टो अर्थः। व्याक्रियन्ते व्युत्पाद्यन्ते शब्दानि इति व्याकरणम्। पुनः भाष्यं सर्वस्मिन्नपि वाङ्मये भाष्याणि तु बहूनि सन्ति, परं महाभाष्यं नाम केवलम् अयमेव ग्रन्थः योऽयं महर्षिणा पतञ्जलिना रचितः। तर्हि महच्च भाष्यं चेति महाभाष्यम्। तत्र पस्पशाह्निकम् अस्य अभिप्रायः अत्यन्तं गाम्भीर्यम् अवदधाति। पस्पशा इति स्पश धातोः अस्य शब्दस्य संरचना, अर्थात् यत्र समेषामपि विषयाणां दिग्दर्शनं वर्तते। यङ्लुकि अच् प्रत्यये कृते सति तत्र पस्पशा इति शब्दः सिद्ध्यति। तत्र बहवः विषयाः पतञ्जलिना समुपवर्णिताः। तर्हि तत्र यतोहि यदा वयं कमपि विषयं चर्चयामः तर्हि तस्याः चर्चायाः प्राक् ये पूर्ववर्णिताः विषयाः भवन्ति तेषां किञ्चित् निदिध्यासनं कृतं स्यात्। तेन विषयोपगमनं सारल्येन भवति। यदा महाभाष्यकारः पस्पशाह्निकं लिखति तस्य वर्णनं करोति तर्हि एतद् अवधेयं यत् महाभाष्यस्य अध्ययनं सरलं नास्ति। यद्यपि सर्वेपि कथयन्ति तर्हि सत्यमपि अस्ति यत् महाभाष्यस्य भाषा संस्कृतसाहित्ये सरलतमा।
अतीव प्राञ्जला गाम्भीर्ययुता भाषा अस्ति। तादृशी भाषा सम्पूर्णेऽपि वाङ्मये अन्यत्र क्वचिदपि न लभ्यते। तथापि तस्य अर्थपरिज्ञानम् अत्यन्तं कठिनं वर्तते। किमर्थं कठिनम् अस्ति? यतोहि महाभाष्यस्य रचना यदा कृता अस्ति तर्हि तत्र केवलं सूत्ररचना नास्ति, केवलं व्याख्यानमात्रं नास्ति, अपि तु एकस्य पस्पशाह्निकस्य अध्ययनस्य कृतेपि तेन जनेन बहूनि शास्त्राणि यदि नाधीतानि स्युः तर्हि तस्य अर्थपरिज्ञानं कर्तुं न शक्यते। पस्पशाह्निकस्य परिज्ञानाय अपि तेन याज्ञिकशास्त्रम् अध्ययनं भवेत्, ब्राह्मणशास्त्राणाम् अध्ययनं कृतं भवेत्, श्रौतशास्त्राणाम् अध्ययनं भवेत्, मीमांसादर्शनस्य परिज्ञानं भवेत्, व्याकरणस्य गाम्भीर्ययुतं ज्ञानं भवेत्, न केवलं व्याकरणस्य सूत्राणाम् अपि तु स्वरप्रक्रियायाः गम्भीरतमं ज्ञानं भवेत्। यदि तादृशं ज्ञानं नास्ति चेत् कश्चिदपि जनः एतद् वक्तुं न पारयति यत् अहं पस्पशाह्निकं सम्यक् प्रकारेण वेदिमि। मम कथनस्य अभिप्रायः यत् निरुक्तकारः एकत्र लिखति यत् पारोवर्यवित्सु खलु वेदित्रिषु भूयविद्यः प्रशस्यो भवति। नैकं शास्त्रम् अध्ययनं गच्छति शास्त्रनिर्णयं। यः एकस्य शास्त्रस्य अध्ययनं करोति सः समग्रशास्त्रस्य परिज्ञानं कर्तुं न शक्नोति। तर्हि महाभाष्यकारः महर्षिः पतञ्जलिः यत् उपवर्णयति तत्र बहूनाम् आकरग्रन्थानां सन्दर्भाः स्वतः उद्भूताः भवन्ति। साम्प्रतिककाले तु एषा परम्परा अस्ति यत् वयं किमपि ग्रन्थविशेषं लिखामः रचयामश्चेत् तत्र वयं प्रायशः प्रमाण उद्धरणपुरस्सरं लिखामः। शोधप्रबन्धरचनारीतिः साम्प्रतिके प्रचलति, टिप्पण्यः भवन्ति। पुराकाले तादृशी स्थितिः नैव आसीत्। सम्भवतः तदानीं तस्य आवश्यकता अपि नैव आसीत्, यतोहि सर्वेपि जनाः बहूनि शास्त्राणि अधीतवन्तः भवन्ति स्म। तर्हि तत्र प्रमाणोल्लेखस्य आवश्यकता न भवति, स्वतः परिजातमेव भवति। महाभाष्यकारः अधुना अहं स्व उपवर्णनं प्रारम्भे व्याकरणस्य शब्दानुशासनस्य यानि प्रयोजनानि सन्ति तेषाम् उल्लेखं करोति। रक्षोः आगम लघुसन्देहाः प्रयोजनम् इत्यारभ्य तानि प्रयोजनानि समपूर्णितानि। पश्चात् अपरः विषयः अङ्गीकृतः भवति। एकम् अत्यन्त महत्वपूर्ण विषयस्य तत्र प्रसङ्गः अस्ति। ये पस्पशाह्निकं पठितवन्तः सन्ति ते जानन्ति यत् तत्र प्रश्नः अस्ति अस्य शब्दानुशासनस्य लेखनम् अधुना करणीयमस्ति तर्हि का रीतिः स्यात्? किं समेषामपि शब्दानां संभारः कर्तव्यः? अहोस्वित् कयाचित् अन्यया रीत्या करणीयमिति। तदानीं पतञ्जलिः वदति यत् तथा न कर्तुं शक्यम्। इन्द्रश्च अध्येता बृहस्पतिश्च प्रवक्ता। इन्द्रः विद्यार्थी आसीत्, अपूर्वः मेधावी छात्रः। महामनीषी बृहस्पतिः तस्य आख्याता उपाध्यायः आचार्यः। वर्षसहस्रं कालं जगाम, न चान्तं जगाम। 100 वर्षे अतीते सति अपि शब्दानां लेखनम् आरब्धम् आसीत्, परं तस्य उपक्रमः समाप्तिं न इतः। अस्मिन् प्रसङ्गे यदा कथं लेखनीयमिति उत्सर्ग अपवादरीत्या लेखनीयमिति महाभाष्यकारेण उपवर्णितम्। एषः क्रमः अग्रे यदा चलति तर्हि तत्र एकः सन्दर्भः समुद्भवति। तत्र प्रसङ्गे अद्योऽयं विषयः शब्दानां ज्ञाने धर्मः आहोस्वित् प्रयोगे। एषः अतीव गम्भीरतमः विषयः। अस्य उपयोगिता साम्प्रतिकसमये अतितरां वर्धमाना अस्ति। सम्पूर्णेऽपि संस्कृतजगति यदि चिन्तनं कृतं स्यात् तर्हि अस्य विषयस्य महती उपयोगिता।
एषः विषयः अग्रे समुपेतः भवति, परं ततः प्राक् महाभाष्यकारः एकं प्रश्नं पूर्वं मध्ये तत्र तस्य उपस्थितिः अस्ति। तत्र एकः प्रसङ्गः भवति, न जाने कियन्तः अत्र अस्पृशाह्निकं स्वहस्ते अङ्गीकुर्वन्तः सन्ति, तथापि अहं श्लोकम् एकं व्याहरामि। रविदत्तजी अस्ति, स यदि अवसरः भवति चेत् मध्ये मध्ये अस्य उपस्थापनमपि कर्तुं शक्नोति। यस्तु प्रयुङ्क्ते कुशलो विशेषे शब्दान् यथावत् व्यवहारकाले स्वनन्तमाप्नोति जयं परत्र वागयोगविद् दुष्यति चापशब्दैः। एतदवधेयं स्यात् समेषामपि जनानां, विदुषां, छात्राणां, शोधार्थिनामपि शब्दः संस्कृते समुक्तः। तर्हि म्लेच्छ शब्दस्य अर्थ एव अस्ति यत् अपभाषितमिति। ये जनाः संस्कृतभाषां वक्तुं न पारयन्ति, यावनीं भाषां वदन्ति, दूरविरहिताः भवन्ति, ते जनाः म्लेच्छा इति संस्कृतभाषया उच्यन्ते स्म। परम् अहम् एतत् तावत् चिन्तयामि यत् प्रायशः परवर्तिकाले म्लेच्छ शब्दः अतीव हीन शब्दरूपेण अंगीकृतः। सामान्यरूपेण स व्यवहारेण आचारेण वा हीन इति नास्ति, परं तस्य मुखे संस्कृतं नास्ति इत्येव तस्य अभिप्रायः। तत्र श्लोके अस्मिन् प्रश्नः अस्ति यद् यः जनः कुशलो विशेषे प्रयुङ्क्ते, अत्र विशेषे इति सन्दर्भ विशेषे तथा विधान शब्दान् यस्य प्रयुक्तं सामर्थ्यम् अस्ति इति। अत्र पैयटः योऽयं प्रदीप व्याख्याकारः तेन उल्लिखितः अस्ति, स एव शब्दः क्वचिदर्थे केनचित् निमित्तेन प्रयुक्तः साधु अन्यथा असाधु। यथा अस्ति अस्व शब्दो धनाभाव निमित्तकः, साधुः जाति निमित्तकी असाधु। अस्वः स्व सकारः दन्त्यसकारः, अस्व इति शब्दः असाधुः नास्ति, परं यदि धनाभाव निमित्तके अर्थे तेन प्रयुज्यते चेत् अस्वः इति शब्दः उचितः। परं यदि जाति निमित्तके अश्व संदर्भ शब्द संदर्भे यदि अस्व इति युज्यते चेत् तस्य प्रयोगः युक्तः नास्ति। तर्हि अत्र पतञ्जलिः अतीव गंभीरं वर्णयति यत् यः जनः अवसर विशेषे युक्तान् शब्दान् प्रयुङ्क्ते, यथावत् प्रयुङ्क्ते व्यवहार समये स जयमाप्नोति। कीदृशं जयमाप्नोति? अनन्तं जयमाप्नोति। कश्च सः? वाग्योगविद्। वाग्योगविद् इति वैयाकरणो नाम वाग्योगविद्। अन्त्यत्र रहस्यं पतञ्जलि स्वयमेव कथयति, दुष्यति अपशब्दैः। यः तथा विधान शब्दान् न प्रयुङ्क्ते सः जनः अपशब्दैः अपशब्द प्रयोगकारणेन दुष्यति, विनष्टः भवति, दोषभाग भवति। तर्हि अत्र पृष्टः अस्ति, प्रसङ्गः सर्वैः अवधेयः स्यात् यत् कथं वाग्योगविद् दुष्यति। यः वाग्योगविद् तस्य दोषः कथम् अस्ति इति। तर्हि पतञ्जलिः उत्तरयति यत् यो हि शब्दान् जानाति अपशब्दान् अपि असौ जानाति। एतद् विशेषरूपेण अवधेयं यत् महाभाष्यकारः पतञ्जलिः तस्य या व्याख्यानशैलिः या शास्त्ररचनापद्धतिः सा अतीव रुचिकरा अपि अस्ति। तत्र तेन वर्णितः विषयः काठिन्यं नैव ददाति। एतदर्थमेव महर्षिणा दयानन्देनापि एकस्मिन् सन्दर्भे लिखितमस्ति यत् ऋषीणां ये ग्रन्थाः सन्ति तेषाम् अध्ययनम् एक गोता लगाना और बहुमूल्य मोतियों का पाना एवं विधम भवति। अस्य प्रायशैव अस्ति यत् स वाग्योगविद् किमर्थं दुष्यति? यतो हि शब्दान् स जानाति, तर्हि शब्दज्ञाने तस्य धर्मः। परं यदि तेन सार्धम् अपशब्दान् अपि जानाति तर्हि अपशब्दज्ञाने अधर्मः। यथा अत्र आचार्यचरणः सन्ति, मिश्रमहाभागाः,
मादृशा जनाः तु केवलं संस्कृतं जानन्ति, हिन्दी भाषां जानन्ति, अन्यासु भाषासु मम गतिः तादृशी नास्ति। एवं श्रद्धेयानां गतिः विविधासु भाषासु। तर्हि अत्र प्रसङ्गः यत् यः जनः संस्कृतभाषायाः शब्दान् जानाति, वस्तुतः पूर्वपक्षः है। अत्र जनेन विदुषा एतद् अवधेयं यत् महाभाष्यस्य सन्दर्भान् सैव स्पष्टं ज्ञातुं शक्नोति यः भाष्यस्य पूर्वपक्ष उत्तरपक्ष इति पक्षद्वयं सम्यक् प्रकारेण निश्चेतुं शक्नोति। यदि कश्चित् जनः पूर्वपक्षमेव उत्तरपक्षम् इति निश्चिनोति अथवा उत्तरपक्षं पूर्वपक्षम् इति निश्चिनोति, तस्य मतिभ्रमः भवति, स सत्यं पन्थानाम् अनुसर्तुं न शक्नोति। तर्हि अत्र सामान्येन परिचर्चा अस्ति, यतोहि योऽयं गम्भीरविषयः ज्ञातव्यः अस्ति, तस्य विषयस्य मीमांसा एवं रीत्या करणीया यत् पुनः संशीतिदेशः अपि न अवशिष्येत। तर्हि अत्र प्रश्नः यत् अपशब्दज्ञाने यदि धर्मः इति उच्यते चेत् ये अपशब्दाः सन्ति तेषां ज्ञाने अधर्मः अपि तु भविष्यति अथवा भूयान् अधर्मः प्राप्नोति। किमर्थम्? यतोहि शब्दाः अल्पीयांशः भवन्ति, अपशब्दाः भूयांशः। एकः शब्दः गौ इति शब्दः, तस्य अपभ्रंशाः शब्दाः तु असङ्ख्याः, गणयितुमपि न शक्यन्ते। यद्यथा गौ इत्यस्य शब्दस्य गावी, गोणी, गोता, गोपोतरिका इत्यमादयः बहवः अपभ्रंशाः। तर्हि यः शब्दान् जानाति स अपशब्दान् अपि जानाति। तर्हि शब्दज्ञाने यदि धर्म इति उच्यते चेत् अपशब्दज्ञाने अधर्मः अपि तु तस्य भविष्यत्येव। तर्हि उत्तरपक्षे भाष्यकारः वर्णयति अथवा वाग्योगविद् इत्यस्य दोषः न भविष्यति। यः अवाग्योगविद्, यः व्याकरणस्य शब्दपरिचयं न ददाति, तस्यैव दोषः इति प्रसङ्गात् पूर्वं स लिखति यत् यः अवाग्योगविद् अस्ति तस्य दोषः किमर्थं न भविष्यति। तर्हि स उत्तरयति यत् तस्य दोषः एवम् अर्थं न भवति, अज्ञानं तस्य धारणम्। यः वैयाकरणः नास्ति तस्य दोषः एवम् अर्थं न भविष्यति, यतोहि अज्ञानं तस्य रक्षकः, अज्ञानं तस्य परिकरः, अज्ञानं तस्य आवरणम्। तर्हि एकः अपूर्वम् उदाहरणं तेन प्रस्तुतमस्ति, नैव एवं न वक्तुं शक्यम्। एषः खलु अज्ञानस्य रक्षणपरिक्रमः उपनिबद्धः भवता स्वयं विषयः न अङ्गीकार्यः। एषः विषमोपन्यासः, एतत् कथनम् अनुचितं। किमर्थम् अनुचितं? यतोहि कस्यचिदपि जनस्य अज्ञानं तस्य रक्षणाय शरणं न भवितुमर्हम्। अत्यन्तम् अज्ञानम् अत्यन्ताय शरणं भवितुं न शक्यम्। कथं? संसारे यदि कश्चित् जनः कस्यापि नियमविशेषस्य उल्लङ्घनं करोति चेत् स पश्चात् वदति, ओहो अहं तु अनेन नियमेन अज्ञातः अस्मि, मम अयं नियमः न ज्ञातः आसीत्। तर्हि स रक्षितुं न पार्यं, रक्षितुं न शक्यं। भाष्यकारः कथयति, यो हि अजानं वा ब्राह्मणं हन्यात् सुरां वा पिबेत् सोऽपि मन्ये पतितः स्यात्, स दोषभाक् तु भविष्यत्येव। तर्हि अनन्तम् आप्नोति जयं परत्र वाग्योगविद् दुष्यति अपशब्दैः। अत्र दोषः वाग्योगविदः वैयाकरणस्य न भविष्यति इति उत्तरपक्षः। दोषः कस्य भविष्यति? जो अवाग्योगविद् अथ यो वाग्योगविद्, विज्ञानं तस्य शरणम्। योऽयं विषयः तेन अङ्गीकृतः अस्ति, यदयं तस्य ज्ञानम् अस्ति, तत् ज्ञानं तस्य रक्षकं भविष्यति। यदा ज्ञानम् अस्ति तस्य दोषः तस्य कृते न भविष्यति। एषः प्रसङ्गः पूर्वमेव उद्धृतः। अधुना यत्र प्रसङ्गः अग्रे अस्ति, यत् ज्ञाने धर्मः आहुस्वित् प्रयोगे, एषः विषयः अत्यन्तं रुचिकरः। न केवलं रुचिकरः इत्येव से समाप्तिः न भवति, अपि तु साम्प्रतिककाले यदा वयं विविधभाषा वैविध्य जगति निवसामः, तदानीम् अस्य महत्त्वं
पूर्वापेक्षया अपि प्रवृद्धमास्ति। यदि समेषां पार्श्वे अस्ति चेत् विषयं द्रष्टव्यः। भाष्यकारस्य प्रसङ्गोऽयमस्ति, ये वैयाकरणाः ते शब्दान् जानन्ति, अन्येपि बहवः जनाः शब्दान् जानन्ति। ये जानन्ति ते तेषां प्रयोगमपि कुर्वन्ति। तर्हि विषयोऽयमस्ति यत् केवलं शब्दानां ज्ञाने एव धर्मः अस्ति अथवा प्रयोगे धर्मः अस्ति। बहवः जनाः सन्ति येषां मस्तिष्के सर्वाणि शास्त्राणि सुरक्षितानि सन्ति, सर्वानपि शब्दान् ते जानन्ति, असंख्यानि शास्त्राणि अधीतानि सन्ति, परं तेषां प्रयोगजातं कर्तुं न तु अवसरः अस्ति न तु तेषाम् अभिरुचिः। तर्हि यदि केवलं ज्ञाने धर्मः चेत् तु ते धर्मवन्तः, यदि प्रयोगे धर्मः तर्हि ते प्रयोगविरहितः धर्मभावेन योक्तुं न शक्यन्ते। तर्हि प्रश्नः अयं यत् शब्दानां ज्ञाने धर्मः आहुस्वित् प्रयोगे। एका श्रुतिः बहुत्र लभ्यते संस्कृतसाहित्ये। महाभाष्यकारणेऽपि अयं सन्दर्भः स्वकीय षष्ठाध्यायस्य कस्मिन् सूत्रव्याख्याने समुद्धृतः अस्ति। एकः शब्दः वार्ता समेषां शास्त्राणाम् एकस्यापि शब्दस्य यदि ज्ञानं, यद्यपि एकस्य शब्दस्य अभिप्रायः तथा नास्ति, किञ्चित् जने सम्यक् ज्ञातः तस्य शास्त्रानुसारं तस्य प्रयोग उपसंहृतिः स्वमस्तिष्के अनुष्ठिता। केवलं ज्ञानं नैव, शास्त्रान्वये इत्येव नैव, अपि तु सुप्रयुक्तः। तस्य पुनः व्यवहारसमये तस्य प्रयोगः कृतः चेत्, अर्थात् प्रसङ्गत्रयं शब्दज्ञानं, तस्य शास्त्रेण सह अन्वयः, पश्चात् तस्य सुप्रयोगः। यदि कश्चित् एतेन कृतेन पथा अनुसरति चेत् स केवलं न केवलम् अस्मिन् लोके अपि तु स्वर्गे लोके कामधुक् भवति। अस्मिन् जगति तु स हितकरं भवत्येव, अपि तु स्वर्गे लोके जन्मान्तरमपि परजन्मनि अपि कामधुक् भवति। समेषामपि कामनानां पूर्तिकरः भवति इत्यर्थः। अत्र प्रसङ्गे प्रदीपकारः कैयटः अस्य व्याख्याने लिखति यत् सम्यक् जातः कामधुक् भवति अस्य विषयः सुप्रयोगात्। सुप्रयोगात् सम्यक् जातस्य अनुमानं भवति। कश्चित् जनः तस्य शास्त्रस्य ज्ञानमस्ति, जानमस्ति, अस्य वयं कथं जानीमः यत् अस्य शास्त्रस्य ज्ञानं सुप्रयोगात्। प्रयोगे यस्य व्याख्यानं ददाति, भाषणं ददाति, शिष्यान् अध्यापयति चेत् परिज्ञानं भवति तस्य शास्त्रस्य ज्ञानमस्ति। केवलं ज्ञानं तस्मिन् सुरक्षितमस्ति इत्येव तस्य प्रयोगः अस्ति चेत् न ज्ञातुं शक्यं यत् तस्य पार्श्वशास्त्रस्य ज्ञानमस्ति। तस्य प्रयोगेण अनुमातुं शक्यं यत् तस्य पार्श्वशास्त्रस्य ज्ञानमस्ति। अपरः सुप्रयोगः कामधुक् भवति, सुप्रयोगं सम्यक् जानाति, एषः अपरः पक्षः। यदि कश्चित् प्रकारेण प्रयोगं करोति चेत् ज्ञानं भवति तस्य शास्त्रस्य ज्ञानमस्ति, और ज्ञानमस्ति चेत् स सम्यक् प्रयोगं कर्तुं शक्नोति।
शास्त्रस्य प्रयोगं न शक्नोति और प्रयोगेन च वयं जानीमः तस्य पार्श्वे ज्ञानमस्ति प्रायशः यद् वयं कस्यचिदपि वक्तुं लक्षणं स्थापयति बहवः क्षमन्तां महोदय। ओम आमां क्षमन्तां महोदय, ध्वनि अवरोधः किञ्चित् भवति मध्ये। साम्प्रतमस्ति इदानीं किञ्चित् सम्यक् मध्ये मध्ये भवति, ध्वनिः विच्छिन्ना भवति। मन्ये नेट्वर्क् समस्या स्यादिति। अधुना आम्, इदानीं किञ्चित् अस्ति, श्रूयते जी। यद् वक्तव्यमेतदस्ति यत् यदि कस्यचिदपि जनस्य व्याख्यान सन्दर्भः अस्माभिः आविष्क्रियते चेत् वयं सूचनां तत्र प्रयच्छामः। एतच्च लिखामः यत् अस्य विषयस्य ते गम्भीरविद्वांसः सन्ति। बहवः जनाः एवं विधाः भवन्ति तस्य विषये किमपि ज्ञानं न रक्षन्ति, तस्य येन विदुषा परिचिताः न भवन्ति, परं ते विश्वसन्ति यत् यतोहि लिखितमस्ति तर्हि तस्य प्रयोगेन वयं कथयामः यत् अस्य शास्त्रस्य ज्ञानं अस्ति। तर्हि प्रयोगेन शास्त्रस्य ज्ञानस्य परिज्ञानं, शास्त्रज्ञानस्य परिचयः अस्ति इति प्रयोगद्वारा और शास्त्रस्य ज्ञानस्य उपयोगः अस्ति। भाष्यकारः अत्र समुपदिशति यत् उभयोः कः विशेषः। प्रयोगे धर्मः ज्ञाने धर्मः इति उभयोः कः विशेषः। अग्रे वर्णयति ज्ञाने धर्मः इति चेत् तथा अधर्मः। यदि वयं कथयामः यत् शब्दानां केवलं ज्ञाने एव धर्मः अस्ति, प्रयोगविषयं न अङ्गीकुर्मः चेत् ज्ञाने धर्मः इति तथा अधर्मः अपि प्राप्नोति। किमर्थम्? यः जनः शब्दान् वेत्ति तस्य शब्दज्ञानस्य धर्मः, परं यथैव सः शब्दान् वेत्ति तेन सह अपशब्दानामपि ज्ञानं स्थापयति। यदि शब्दानां ज्ञाने धर्मः चेत् अपशब्दज्ञाने अधर्मः प्राप्नोति। एवं प्रसङ्गः मया पूर्वं कृतः अस्ति, तस्य अत्र आवृत्तिः इव अस्ति। अथवा भूयानधर्मः प्राप्नोति यतोहि अपभ्रंशशब्दानाम् अधिक्यमस्ति। तर्हि लिखति यत् आचार्य नियमः। आचार्यस्य अभिप्रायः अत्र अस्ति प्रयोगे। केवलं ज्ञाने धर्मः इत्येव नास्ति, अपि तु यदा शब्दानां ज्ञानेन सार्धं तेषां प्रयोगं करोति चेत् तादृशः नियमः प्राप्यते। आचार्य पुनः ऋषिः नियमं वेदयति। ये असुराः सन्ति, राक्षसाः, मृच्छाः, तेषाम् एकम् उद्धरणं प्रसङ्गमत्र स्थापयति। ते असुराः हेलय इति कुर्वन्तः पराबभूः। अत्र हेलयः इत्यस्य अर्थः ते अरयः। उच्चारणेन अपभ्रंशरीत्या वा ते रेफस्य स्थाने लकारं कृतवन्तः। ते असुराः हे अरयः इत्यस्य स्थाने हेलयः इति कुर्वन्तः पराबभूः इति आचार्यनियमः। तर्हि यदि उच्चारितवन्तः तदानीं ते दोषभाजः अभवन्। तर्हि केवलं ज्ञाने धर्मः इत्येव न, अपि तु प्रयोगे नियमः इति सः अत्र उपस्थापयति। अत्र सामान्यतः आचार्य इति प्रयोग विषय। यहाँ पर प्रदीप लिखता है ऋषि ही वेदः। ऋषि का अर्थ यहाँ पर है वेद, अर्थात वेद वाक्य, ब्राह्मण वाक्य, उसका ये संदर्भ यहाँ पर उद्धृत किया गया है। प्रयोग के विषय में ये नियम वस्तुतः ही प्रयोगे। तर्हि यदि शब्दस्य ज्ञाने धर्मः इत्यनेन दोषभागः भवति चेत् वयम् अङ्गीकुर्मः यत् ज्ञाने धर्मः इत्येव नास्ति, अपि तु तेषां प्रयोगे धर्मः। तर्हि भाष्यकारः स्वरीत्या उपस्थापयति प्रयोगे सर्वलोकस्य।
यदि प्रयोगे धर्मः अधिक्रियते शब्दानां चेत् सर्वस्य लोकस्य अभ्युदयः स्यात्। यदि प्रयोगे धर्मः सर्वः लोकः अभ्युदयेन युज्येत तर्हि महाभाष्यकारस्य सा सहजा पद्धतिः अस्ति। स प्रसङ्गं प्रश्नम् सहजरूपया वर्णयति यत् कस्य इदानीं भवतो मत्सरः इति सर्वो लोको अभ्युदयेन युज्येत। अत्र भवता का अभिप्सा अस्ति, का चिन्ता अस्ति, किमर्थं भवान् असन्तुष्टः कति भाति? एतद् युक्तमस्ति यत् सर्वस्य लोकस्य अभ्युदयः स्यात्, भवितव्यमेव। तर्हि उत्तरं यत् न खलु कश्चित् मत्सरः, मम मत्सरः नास्ति, मम ईर्ष्या न वर्तते अत्र, अपि तु वर्णयति यत् प्रयत्नानर्थक्यं भवति। प्रयत्नानर्थक्यं नाम फलवता प्रयत्नेन भवितव्यं, न च प्रयत्नः फलादि व्यतिरेच्यः। एकः जनः बहूनि वर्षाणि संयोज्य व्याकरणशास्त्रस्य अध्ययनं कृतवान्। तस्यापि केवलं ज्ञानेन धर्मः नास्ति, केवलं प्रयोगेण धर्मः इति अङ्गीक्रियते चेत् सपि शब्दान् प्रयुङ्क्ते। एकः अपरः जनः येन व्याकरणशास्त्रस्य अध्ययने प्रयत्नः न कृतः, सपि शब्दान् प्रयुङ्क्ते। यदि केवलं प्रयोगे धर्म एव चेत् प्रयत्न अनर्थक्यं भवति। महान् परिश्रमः समयतेन योजितः स्वाहितः स अतिवाहितस्य और प्रयत्नश्च फलादि व्यतिरेच्यः न भवेत्। यदि केवलं प्रयोगे धर्म भविष्यति चेत् बहवः जनाः एव सन्ति ये शास्त्राणि बहूनि शास्त्राणि अधीतानि, तेषां च प्रयोगे सर्वत्र अवसरः न लभ्यते। यदि केवलं प्रयोगे धर्म चेत् प्रयोग अवसरः तु स्वल्पतमः, तस्मिन् अवसरे धर्मः। अन्यथा यदपि शास्त्राध्ययनं कुर्वन्ति चेत् तत्र अवसरः धर्मस्य इति वक्तुं न शक्यम्। तर्हि पुनः प्रश्नः भवति, ननु यत् कृतप्रयत्नाः ते साधीयः शब्दान् प्रयोक्ष्यन्ते, ते एव साधीय अभ्युदयेन योक्ष्यन्ते। ये जनाः व्याकरणशास्त्रे कृतश्रमाः भवन्ति, ये तु तैः परिश्रमः कृतः अस्ति चेत् प्रयत्नस्य आधिक्येन ते उत्तमोत्तमान् शब्दान् प्रयोक्ष्यन्ते। तेषां च अधिक उत्तम शब्द प्रयोगद्वारा तेषां धर्मस्य आधिक्यं भविष्यति। यः जनः प्रयत्नविरहितः भवति, व्याकरणशास्त्रे प्रयत्नं न कृतवान्, तस्य धर्मस्य आधिक्यं न भविष्यति इति अर्थः। तदानीम् एकं व्यावहारिकं प्रसङ्गम् अत्र उपस्थापयति। सर्वेपि जानन्ति, कस्यापि अपरिचितः विषयः नास्ति, व्यतिरेकः लक्ष्यते। दृश्यन्ते हि कृतप्रयत्नाश्च अप्रवीणाः, अकृतप्रयत्नाश्च प्रवीणाः। तत्र फलव्यतिरेको स्यात्। वयं साम्प्रतिकसमये अपि पश्यामः यत् बहवः जनाः एवं विधाः सन्ति ये व्याकरणशास्त्रे प्रयत्नं कृतवन्तः, तेषां शास्त्र अधिकारः अपि अस्ति, परं ते कृतप्रयत्नः व्याकरणशास्त्रे कृतभूरिपरिश्रमः अपि यदा प्रयोग अवसरः भवति चेत् उत्तम शब्दान् अवसर विशेष अनुकूलवतः शब्दान् प्रयोक्तुं न शक्नुवन्ति। तर्हि पुनः कथयति यत् तत्र फलव्यतिरेकस्य, यदि केवलं प्रयोगे धर्म इति उच्यते चेत् फलव्यतिरेकः भविष्यति। तर्हि भाष्यकारः कथयति यत् केवलं शब्दानां ज्ञाने धर्मः इत्यपि नास्ति, केवलं शब्दानां प्रयोगे धर्मः इति अपि नास्ति। किं तर्हि वास्तवं किमस्ति? शास्त्रपूर्वके प्रयोगे अभ्युदयः तत्तुल्यं वेदशब्देन।
केवलं शब्दानां ज्ञाने धर्मः अथवा केवलं शब्दानां प्रयोगे धर्मः इत्येव पूर्तिः नास्ति, अपि तु शास्त्रपूर्वक प्रयोगे अभ्युदय। यदा वयं शब्दानां प्रयोगं कुर्मः चेत् तस्य प्रयोगात् पूर्वं शास्त्रदृष्टिः स्यात्। शास्त्रपूर्वकं यः शब्दान् प्रयुङ्क्ते स्वाभ्युदयेन युज्यते। शास्त्रपूर्वकम् इति नाम व्याकरणादि शास्त्राणां परिजानपुरस्सरं शब्दानां प्रयोगः। यदि कश्चित् जनः शास्त्राध्ययनं न कृतवान्, केवलं भाषामाध्यमेन जनसम्पर्कमाध्यमेन शब्दपरिजानं विधाय उत्तमोत्तमशब्दान् प्रयुङ्क्ते चेत् तस्यापि अभ्युदयः न भवति। यः जनः पथद्वयेन युक्तः अस्ति, अर्थात् अध्ययनमपि अस्ति, प्रयोगमपि उत्तमरीत्या करोति, अथ च शास्त्राध्ययनमपि कृतवान् अस्ति, तस्यैव अभ्युदयः। शास्त्रपूर्वकं यः शब्दान् प्रयुङ्क्ते तस्य अभ्युदयः। तत्र च वदति यत् एतद् वेदशब्देन तुल्यं। वेदोनामत्र ब्राह्मणादिशास्त्राणां वाक्यं। यो अग्निष्टोमेन यजते यः चैनं वेद। मया पूर्वमपि एतत् अभिहितमासीत् यद् महाभाष्यस्य अध्ययनं केवलं भाषा सरला इति रीत्या कर्तुं न शक्यम्, अपि तु तस्य अध्ययनार्थम् इतरेतरशास्त्राणाम् अपेक्षितमस्ति। अग्निष्टोमसन्दर्भे अष्टत्र लिखितं भवति, प्रायशः सर्वत्र वाक्यमेतद् आगच्छति यत् यः यजते यः पूर्णं वेद। वेद इति महत्त्वतमं। बहवः जनाः यज्ञविधानम् आचरन्ति, परं यज्ञविधानस्य याः प्रक्रियाः सन्ति तासां प्रक्रियाणां रहस्यं न विदन्ति चेत् तेषां कृते तस्य शास्त्रप्रक्रियायाः यज्ञप्रक्रियायाः तथाविधः लाभः न भवति। अग्निष्टोमं तेषां रहस्यमपि वेत्ति, तेन अभ्युदयेन युक्तः भवति। नाचिकेतं चिनोते एनं वेद चिनोते, अत्र परिसमाप्तिः नास्ति, वेद इत्यपि युक्तमस्ति। अर्थात् सः प्रयोगः भवेत्। व्यवहारेपि यज्ञादिविधानं साम्प्रतिक समये वयं सर्वत्र पश्यामः। जनाः यज्ञप्रक्रियां विदधति, परं तत्र याः अनुष्ठानरीतयः सन्ति तासां परिज्ञानं तेषां न भवति। तर्हि तस्य अनुष्ठानस्य सुमहद् यावद् अपेक्षितं लाभः भवति तथा न भवति। अत्र वदति यत् अस्य अपरः अपि एकः अर्थः अस्ति श्लिष्टरीत्या। यथा वेदशब्दाः नियमपूर्वकम् अधीताः फलवन्तो भवन्ति, एवं यः शास्त्रपूर्वकं शब्दान् प्रयुङ्क्ते स्वाभ्युदयेन युज्यते। पूर्वं तु आसीत् वेद इति अनुष्ठानं तस्य रहस्य अभिज्ञानं, परमत्र कथयति यथा वेदशब्दाः प्रयुक्ताः केवलम् एकस्मिन् दिवसे वेदाध्ययनं न भवेत्, अपि तु सततं नैरन्तर्येण अधीताः शब्दाः फलवन्तः भवन्ति। तथैव यः जनः शब्दान् प्रतिदिनं नित्यं सातत्येन शास्त्रपूर्वकं प्रयुङ्क्ते सः अभ्युदयेन युज्यते, नान्यः जनः। पुनः प्रथमपक्षस्य अभिप्रायं पुनः उपस्थापयति, अथवा ज्ञानेव धर्मः। ज्ञाने धर्मः, शब्दानां ज्ञाने धर्मः। तर्हि अत्र कथयति यत् आश्चर्यं, पूर्वं भवता उक्तम् आसीत् यत् शब्दानां ज्ञाने धर्मः चेत् अपशब्दानाम् अपि ज्ञानं तेन साहित्येन एव उपयुक्तं भवति चेत् अपशब्दानां ज्ञाने अधर्मः प्राप्नोति। ननु च उक्तम् आसीत् ज्ञाने धर्मः इति चेत् तथा अधर्मः अपि। तर्हि अत्र अत्यन्तं महत्त्वपूर्णः विषयः। भाष्यस्य दृष्टिः साम्प्रतिक समये सर्वे अवधेया। विशेषरूपेण संस्कृतज्ञैः जनैः एषा दृष्टिः अवधेया स्यात्
यत् महाभाष्यकारः अत्र कं प्रसंगविशेषं निर्दिशति। पूर्वम् उक्तम् आसीत् यदि ज्ञाने धर्मः, शब्दानां ज्ञाने धर्मः चेत् अपशब्दानाम् अपि परिग्रहणे तत्र अधर्मः अपि प्राप्नोति। परम् अधुना भाष्यकारः उत्तरपक्षरूपेण विशेषरूपेण इङ्गितेन चेष्टितेन अत्र सङ्केतयति यत् नैष दोषः। सत्यं किमस्ति? शब्दप्रमाणकः वयं ये वयं संस्कृताध्येतारः, ये वयं संस्कृतमार्गानुयायिनः, ये वयं भाषा विज्ञान पथः अनुसारिणः वयम् अत्र स्मः, ते शब्दप्रमाणकः। यत् शब्दः तदस्माकं प्रमाणम्। शब्दः कः? शब्दः इति सामान्यं नैव, सर्वे वदन्ति आप्तोपदेशः शब्दः। ये शिष्टाः जनाः सन्ति तैः निर्दिष्टः शब्दः एव शब्दः भवति। आप्तजनैः निर्दिष्टः एव शब्दः उच्यते, न तु सामान्य शब्दः। शब्दप्रमाणकः वयं यत् शब्दाः तदस्माकं प्रमाणम्। शब्दस्य किमाह? शब्दश्चाह यत् शब्दज्ञाने धर्मः। तत्र न उक्तं यत् अपशब्दज्ञाने अधर्मम् इति। ऋषिभिः शब्दज्ञाने धर्मः इत्येव उक्तमस्ति, अपशब्दज्ञाने अधर्मः इति न उक्तमस्ति। अस्य को अर्थः? अस्य अर्थः अस्ति यच्च पुनः अशिष्टम् अप्रतिषिद्धं भवति जगति नैव तद्दोषाय भवति न अभ्युदयाय। अस्मिन् जगति यथा वयम् अस्माकं जनानां यः बहव्यः क्रियाः भवन्ति, ऐच्छिक्रियाः, तेषां सन्दर्भम् अत्र प्रयुङ्क्ते भाष्यकारः यथा हिक्कित हसित कण्डूयितानि नैव दोषाय भवन्ति न अभ्युदयाय। आदिवसे यद् वयं शास्त्र अध्ययनं कुर्मः, धर्मकार्यं कुर्मः, अन्येषां जनानां साहाय्यम् आचरामः, तेषामेव विशेष क्रिया विशेषणामेव लाभः भवति, तेषामेव धर्मः भवति। परं तेन सहितम् आदिवसे यद् वयं बहुवारं हिक्कितं कुर्मः, हिच्की, बहुवारं हसामः, बहुवारं कण्डूयितम् आचरामः, खर्जुः, खीचना, यः एतादृश्यः क्रियाः सन्ति अस्माकम् आदिवसे भवन्ति एव, सहजं भवन्ति एव। एतादृशीनां क्रियाणां न तु अभ्युदयः न दोषः। एताः क्रिया अभ्युदयाय अपि न भवन्ति, दोषाय अपि न भवन्ति। तथैव शब्दप्रमाणतः वयं शब्देन चेत् उक्तमस्ति यत् शब्दानां ज्ञाने धर्मः। ये अपशब्दाः सन्ति स्वतः निकृताः सन्ति, ते न तु केनापि शिष्टाः न सन्ति, न च केनापि प्रतिषिद्धाः सन्ति। तर्हि तेषां परिज्ञानम् अधर्माय न भवति, तेषां संग्रहणम् अधर्माय न भवति। उत्तमशब्दानां शिष्टशब्दानां परिज्ञानं धर्माय भवति, परम् अपशब्दानां ज्ञानम् अधर्माय न भवति। साम्प्रतिकसमये यस्य अभिप्रायः किमस्ति? यदा कश्चिदपि जनः संस्कृतभाषां शिक्षते चेत् तेन सह यः अन्याः भाषाः सन्ति तेषामपि ज्ञानम् अवश्यमेव करणीयं। स्वयं भाष्यकारः लिखति अथवा अभ्युदयाय एव अपशब्दज्ञानं शब्दज्ञाने, अपशब्दानामपि। वस्तुतः अपशब्दम् इति अस्माकं मनसि यदा उच्यते चेत् सहजं वयं जानीमः यत् अपशब्दः इति अपभ्रष्ट एवं नास्ति। अपि तु रहस्यमेतदस्ति यत् भाष्यकारः अति उत्तमं प्रकटयति, यद् विशेषरूपेण संस्कृतपरम्परा अनुयायिनां कृते उपयोगी अस्ति, यत् अपशब्दानां ज्ञानं शब्दज्ञानस्य कृते धर्मभूतः अस्ति। तस्यैव अभ्युपायः, तस्यैव उन्नतये सहयोगी अस्ति। कथं सहयोगी अस्ति? यो हि अपशब्दान् जानाति
शब्दानपि असौ जानाति तदेवं ज्ञाने धर्म इति ब्रुवतः अर्थात् आपन्नं भवति अपशब्दज्ञानपूर्वके शब्दज्ञाने धर्मः। अर्थात् यदि जनः अपशब्दपरिचितः एव न भवति, केवलं शब्दैः परिचितः चेत् संसारे तस्य वासः कर्तुं न शक्यम्। स तु वैरागी स्यात्, यतोहि संसारे सर्वे जनाः शब्दवन्तः न भवन्ति, अल्प्यांश एव जनाः शब्दविदः भवन्ति, अधिकतरः जनाः अपशब्दविदः एव संस्कृतभाषाम् अतिरिच्य भाषमाणाः भवन्ति। तर्हि यः संस्कृतज्ञः केवलं शब्दान् एव अर्थात् संस्कृतशब्दान् एव जानाति, अन्यासां भाषाणां परिचयं न अवदधाति चेत् तस्य अभ्युदयः न भवति। तर्हि अपशब्दानां ज्ञानं शब्दानां ज्ञाने निश्चलीभूतः अस्ति। यदा वयम् उच्चारयामः ज्ञाने धर्मः, अस्य अभिप्रायः अस्ति यत् अपशब्दज्ञानपूर्वके शब्दज्ञाने धर्मः। ज्ञाने धर्मः इतस्मात् पूर्वम् एतद् योजितं भवति यत् अपशब्दानां ज्ञानं कुर्वन् यदि वयं शब्दज्ञानं कुर्मः चेत् अधिकेन धर्मेण संयुक्ताः भवामः। एतदर्थम् एकः अपरापि प्रसङ्गः, अहमत्र एकं प्रसङ्गम् अपि उपस्थापयितुम् इच्छामि यत् महाभाष्यकारः योऽयं प्रसङ्गः उपस्थापितवान् अस्ति। न जाने अत्र मीमांसा दर्शनेन कियन्तः जनाः परिचिताः सन्ति। तत्र पतञ्जयिनी प्रणीते मीमांसा दर्शने एकम् आगच्छति टीकाधिकरणम्। साम्प्रतिकसमये तु टीकः इति शब्दः सर्वजन सुपरिचितः अस्ति। टीकः इति कोकिलः, परभृत् सर्वेपि जानन्ति। परम् एकस्मिन् समये यदा जैमिनिना ग्रन्थोऽयं रचितः आसीत् तदानीम् एषः प्रसङ्गः तेन अधिकृतः अस्ति यत् पिक् शब्दस्य प्रयोगः बहुत्र लभ्यते। परं ते जनाः न वदन्ति यत् पिक् शब्दस्य अर्थः कः अस्ति। कोकिल इति अर्थः भ्रष्टः, जनाः ज्ञानविहता अजायन्ते। तर्हि ये ऋषयः आसन् ते आसुरदेशेषु गतवन्तः शब्दन्वेषणाय कि अस्य शब्दस्य क्वचित् प्रयोगः अस्ति वा। तर्हि आसुरदेशेषु पिक शब्दस्य प्रयोगः लभ्यते स्म। एकस्मिन् देशे ते गतवन्तः, तत्र पिक पिक इति उच्चारयन्ति। यद्यपि सः संस्कृतदेशे एव आसीत्, म्लेच्छदेशः आसीत्, परं ते पिक शब्दस्य उच्चारणं कुर्वन्ति स्म। तर्हि ऋषिभिः तत्र गत्वा ज्ञातं यत् ओहो पिक शब्दः अत्र एते जनाः उच्चारयन्ति पिक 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 इति। पिक शब्दस्य कोकिल इत्यर्थः। तर्हि यदि वयं साम्प्रतिक समये शास्त्राणां वेदानाम् अन्येषामपि गंभीरम् अर्थं ज्ञातुम् इच्छामः चेत्, यतोहि संस्कृतशब्दस्य संस्कृतभाषायाः या शब्दसमृद्धिः अस्ति, एतस्याः भाषायाः सहस्रशः शब्दाः संस्कृतभाषाकोशात् विलुप्ताः, परम् अन्यासु भाषासु समुपलब्धाः। तर्हि अपशब्दज्ञानपूर्वकं यदि शब्दज्ञानं वयं कुर्मः चेत् भूयसा अभ्युदयेन युक्ताः भवामः इति भाष्यकारः। अत्रान्ते कूपखाननस्य उदाहरणमपि अत्र योजितः अस्ति। कूपखानकम् अस्माकं ये जनाः ग्रामपरिवेशात् परिचिताः सन्ति ते जानन्ति, यदा कूपखननं क्रियते चेत् किं भवति। भाष्यकारस्य अपि पुण्यां पङ्क्तिम् अत्र वच्मि पूर्वं, तदनन्तरमस्य व्याख्यानं विधास्यामि। अथवा कूपखाननवद् एतत् भविष्यति। तद्यथा कूपखानकः कूपं खनन् यद्यपि मृदा पांशुभिश्च अवकीर्णो भवति, सो अप्सु सञ्जातासु तथैव तं गुणम् आसादयति येन च स दोषो निर्हण्यते, भूयसा च अभ्युदयेन योगो भवति। भवद्भिः जातं स्यात् यत् महाभाष्यकारस्य शैली कीदृशी उत्तमा अस्ति। यदा जनः कूपखननम् आरभते चेत् स जानाति यदा वयं कूपस्य खननं विधास्यामः चेत् पांशुभिः अवकीर्णाः भविष्यामः, भवति एव। परं तेन सह एतदपि ज्ञायते
यदा जलोद्गतिः भविष्यति तदानीं तेनैव जलेन यदयं पांशुभिः अवकीर्णः तस्य निवारणमपि तेनैव जलेन भविष्यति। तथैव अत्रापि एवमेव अस्ति। यत् अपशब्दानां ज्ञानेन सहितमिति शब्दानां ज्ञानं क्रियते चेत् एवम् इहापि अपशब्दज्ञाने अधर्मः। यद्यपि अपशब्दानां ज्ञाने अधर्मः अस्ति इति भाष्यकारः कथयति, परम् अपशब्दानां ज्ञाने अधर्मः तेन सह एव वयं शब्दानां ज्ञानम् अधिगतम् अस्ति, तेन शब्दज्ञानेन वयं धर्मः, तेन धर्मेण अपशब्दानां ज्ञाने वयम् अधर्मः जातः आसीत्, स दोषः निर्हन्यते, तस्य दोषस्य हानिः भवति, जनश्च शुद्धः परिशुद्धः संजायते। दोषः तेषां भवति ये जनाः केवलम् अपशब्दानामेव ज्ञानम् अधिकुर्वन्ति, संस्कृतभाषां ये न अधीयते, केवलम् अन्यासां भाषाणामेव परिज्ञानम् अस्ति, संस्कृतभाषायाः आर्षभाषायाः देववाण्याः परिज्ञानं न रक्षन्ति, केवलम् अपशब्दानामेव ज्ञानेन युक्ताः सन्ति, तर्हि ते अधर्मवन्तः। तर्हि अनेन इंगितेन एतदपि योजितमस्ति भाष्यकारेण यत् सर्वैरपि जनैः अन्यासां भाषाणां ज्ञानं तु कर्तव्यमेव, परं यदि संस्कृतभाषायाः ज्ञानं न क्रियते चेत्, शास्त्राध्ययनं न क्रियते चेत् ते धर्मभाजः न भवन्ति, ते अधर्मभाजः एव भवन्ति। तर्हि धर्मयोजनाय जनः अपशब्दानामपि ज्ञानम् अवश्यं कुर्यात्, तेन सह संस्कृतभाषायाः परिज्ञानं कुर्यात्, अपशब्दज्ञानस्य च उपयोगं कुर्यात् संस्कृतशब्दानां, वैदिकशब्दानाम्, आर्षपरम्परा संयुक्तशब्दानाम्, उत्तमोत्तम शब्दानां परिज्ञानाय। तर्हि मन्यत्र अत्र अवसरस्य परिसमाप्तिः भवति, परम् अन्ते एकः प्रसङ्गः अपरापि अधिकृतः अस्ति। यतोहि भाष्यकारस्य दृष्टिः महती सूक्ष्मेक्षिका वर्तते भाष्यकारस्य, अत्यन्तं गंभीरतमा रचना अस्ति। ऐसा कथयति यत् पूर्वं भवता उक्तम् आसीत् आचार्यनियमः इति, तस्य अधुना कीदृशी समाप्तिः? तर्हि प्रसङ्गः अत्र भाष्यकारेण उपस्थापितः अस्ति यत् पुराकाले यर्वाण तर्वाण नाम ऋषयो बभूवुः, ते प्रत्यक्षधर्माणः पर अपरज्ञाः विदित विदितव्याः अधिगतयाथ तथ्या। अर्थात् ऋषयः अवर्तन्तः, द्वौ ऋषयौ, तेषां नाम यर्वाण तर्वाण इति नामानौ द्वौ ऋषि। ते प्रत्यक्षधर्माणः आसन्, परं तेषां दोषः कः आसीत्? भवन्तः समेऽपि जानन्ति यत् बहवः विद्वांसः भवन्ति, परं विदुषामपि जीवने काश्चन त्रुटयः भवन्ति, सहजमस्ति, दोषाः अपि भवन्ति। कश्चिदपि जनः सर्वथा दोषशून्यः न भवितुम् अर्हति। तर्हि अत्र प्रसङ्गम् उपस्थापयति यत् ते ऋषयः, तैः ऋषिभिः यद्वा न तद्वा नः, यद्वा नः तद्वा नः इति शब्दद्वयस्य प्रयोगसन्दर्भे ते सामान्ये भाषायां प्रयोगं कुर्वन्ति स्म, तदानीं ते वदन्ति स्म यर्वाणः तर्वाणः। अभिरुचिः साम्प्रतिक समये अपि अभिरुचिः भवति, तेषाम् ईदृशी व्यवस्था आसीत्। ते भाषासन्दर्भे यद्वा नः तद्वा नः इति शब्दप्रयोगसन्दर्भे यदा भाषायाम् उच्चारयन्ति स्म तदानीं न जाने स्वकीयं वैशिष्ट्यम् आधापयितुम् एताम् इच्छा आसीत् वा, यद् यर्वाणः तर्वाणः इति वदन्ति स्म, परं यदा यज्ञावसरः भवति, पुण्यकर्मावसरः भवति, तदानीं ते तस्मिन् कर्मणि न, तर्हि ते दोषभाजः न बभूवुः इति भाष्यकारस्य अभिप्रायः। अर्थात् योऽयं प्रसङ्गः पूर्वम् उच्चारितः आसीत् आचार्यनियमः इति,
भाषायां तस्य उपयोगः नास्ति। ये पुनः असुरः याज्ञकर्मणि तै अपभाषितं ततस्ते पराः। ये ऋषयः आसन् तै याज्ञकर्मणि न अपभाषितं तर्हि तेषां पराभवः नैव आसीत्, ते अनन्तं जयम् आप्नुवन्। परं ये असुरः ते याज्ञकर्मणि अपभाषितं तर्हि ते पराः। तर्हि प्रसङ्गोऽयमत्र समाप्तिमेति सामान्येन उपसंहृतिरूपेण वक्तुं शक्यं यत् शब्दानां ज्ञाने धर्मः, परम् अपशब्दज्ञानपूर्वके शब्दज्ञाने धर्मः इति शास्त्रनिश्चयः, भाष्यकारस्य दृष्टिः। तेन यदि वयं बहूनां गम्भीरविषयाणाम् अपि ज्ञानम् अधिगन्तुम् इच्छामः चेत् अन्यासां भाषाणां साहाय्यं तत्र उपयोगी भवति। मन्ये यद् मया इङ्गितमासीत्, मया ज्ञातमासीत् तद् मया अत्र प्रस्तुतीकृतमस्ति। आचार्यचरणाः सम्प्रति निवेद्यन्ते यद् विषयः अस्मिन् स्वकीयया आशीर्वचोभिः अनुगृह्णन्तु। ओम् धन्यवादः। रविदत्त जी। ओम। आम् आम्, अग्रे भवन्तः पन्थान् अनुसारयन्तु। प्रथमं धन्यवादान् वयं ज्ञापयामः महोदयानां। पुनः येऽपि अत्र प्रश्नान् प्रष्टुम् इच्छन्ति वा अथवा चर्चायै भवतां स्वागतमस्ति। ये प्रतिभागिनः ते अवश्यमेव अस्मिन् सन्दर्भे अस्मिन् विषये स्वचर्चाद्वारा अस्य विषयस्य किञ्चित् इतोपि प्रसारम् इतोपि अस्य प्रसारणं भविष्यति इति अहं निवेदयामि। ये प्रतिभागिनः ते कृपया स्वटिप्पणी द्वारा वा जिज्ञासा काचिदस्ति चेत् प्रश्नाः सन्ति चेत् भवन्तः अत्र चैट बॉक्स मध्ये लिखित्वापि पुनः अनम्यूट कृत्वा भवन्तः स्ववचोभिरपि अत्र प्रस्तोतुं शक्नुवन्ति। स्वागतमस्ति। ओम ओम नमो नमः। हेलो, आमां नमो नमः। अहं डॉक्टर प्रियंका आर्या जम्मू विश्वविद्यालयतः वदामि। आं स्वागतं दृश्यः। आचार्यवर्याणां बहु शोभनं, बहु सुष्ठु, बहु सरलतया गंभीर विषये अपि एवं विधा प्रस्तुतिं श्रावं मनो मे मोमुद्यते। प्रश्नास्तु न सन्ति, यतोहि श्रवणकाले एव यापि प्रश्नाः आसन् ते सर्वे समाधानम् अकुर्वन् आचार्यवर्याः। तर्हि अहं वारं वारं प्रसीदामि और किं कथयामि। अलं मम कोऽपि प्रश्नः नास्ति, परम् आचार्यचरणानाम् आधुनिक काले बहु शोभनं, बहु सुष्ठुतया प्रतिपादनं कृतवान्। एतदर्थम् अहं साधुवादं ज्ञापयामि। धन्यवादः। धन्यवाद प्रियंका जी, धन्यवाद। रविदत्त जी। यतोहि योऽयं विषयः वर्तते, अस्य भाषायाः शब्दाः सर्वत्र ते शब्दाः ओम ओम ओम।
तत्र मिश्रगुरवः किञ्चित् वदन्ति स्म किन्तु तेषां ध्वनिः स्पष्टा आम् न आम् श्रूयते मन्ये तत्र आम् तन्तुसमस्या स्यादिति। आम्। किमहं वच्मि सर्वे ऐसे कुछ लोग हिंदी में बोलूं क्या? शब्दाः ये सन्ति ते शब्दाः संस्कृतात् गताः अर्थान्तरं क्वचित् प्राप्ताः रूपान्तरं प्राप्ताः यथा स्वयं पतञ्जलिः उदाहरति गौ इति एकः शब्दः तस्य गावि गुणि गोता गोपुतलि एवं अनेके शब्दाः रूपान्तराः उपयुक्तानि तत्र तत्र भाषासु ते शब्दाः तो ते शब्दाः शब्दाः न शब्दाः। यदा विचारः भवति भाष्यकारः नाम तत्र मुनित्रये अन्तिमः। एते मुनयः यद् वदन्ति तत् विश्वस्य सर्वभाषाणां कृते सामान्यतया कश्चन संकेतोऽपि भवति। अपि च विशिष्य लौकिकसंस्कृते पूर्णसंकेतग्रामः भवति। किञ्चित् संकेतः वैदिकभाषायाः कृते अपि भवति। एतावत् अस्माकं पाणिनीयं तन्त्रम्। तर्हि अपशब्दानां या अपशब्दता भाषान्तरविशेषनिष्ठा न सन्ति। तर्हि तत्र ते शब्दाः अत्र अपशब्दाः। तथैव म्लेच्छधातुः द्विधा आयाति धातुपाठे म्लेच्छति म्लेच्छयति इति संस्कृतभाषायाः दृष्ट्या ये तां भाषां न जानन्ति ते म्लेच्छाः। संस्कृतभाषादृष्ट्या ते म्लेच्छाः। आर्याणां दृष्ट्या ते म्लेच्छाः। यतो आर्यशब्दस्यापि एकः भाषाविज्ञानकः अर्थः भवति संस्कृतभाषी। तर्हि अपशब्दत्वं वर्तते। पुनः तत्र एकः सिद्धान्तः वर्तते भ्रमात् शाब्दबोधः। यदा अपशब्दज्ञानपूर्वं वयं शब्दज्ञानं कुर्मः, यथा इदानीं बहु शोभनतया प्रतिपादितम्, अपशब्दज्ञानपूर्वके शब्दज्ञाने धर्मः, अपि च अपशब्दपूर्वक ये ज्ञानं तज्ज्ञानपूर्वके प्रयोगे धर्मः। तन्नाम कथमपि कदाचित् एषोऽपि विमर्शः भवितुं शक्यते। अपशब्दज्ञानेऽपि धर्मांशः, अपशब्दज्ञानपूर्वक शब्दज्ञानेऽपि धर्मांशः, पुनः अपशब्दज्ञानपूर्वक शब्दज्ञानपूर्वक प्रयोगे धर्मः पूर्णतां प्राप्नोति। यथा होत्रेण जुहुयात् स्वर्गकामः इति ब्राह्मणवाक्यम् उद्दिश्य कोऽपि तस्य अर्थबोधादिकं कृत्वा परिज्ञाय यदि नाम अग्निहोत्रं न जुहोति तर्हि तस्य धर्मः पूर्णः न भवति, किन्तु अल्पीयान् धर्म एव भवति। तर्हि ज्ञाने धर्म उत प्रयोगे इति वाक्यस्य अहमेवम् अर्थं बुध्यामि। धर्म इति पूर्णः धर्मः। ज्ञानमात्रे पूर्णः धर्मः उत प्रयोगमात्रे पूर्णः धर्मः।
तर्हि सिद्धान्ततः किं भवति न ज्ञानपूर्वक प्रयोगे पूर्णधर्मः। धर्मो नाम अपूर्वविशेषः, एवञ्च धर्मो नाम अपूर्वविशेषः, इष्टापूर्वः अनिष्टापूर्वः। तर्हि तद्वयं प्रतिभासं योजयित्वा भाष्यकारस्य वचनं परीक्षितुं शक्नुमः। पुनः तत्र यच्च विवरणं वर्तते तद् बहु शोभन उद्धरणपूर्वकमपि तद् प्रस्तुतं वर्तते। पुनः तत्र नामश्लोकाः युङ्क्ते, एतत्तु कात्यायनस्य श्लोकः तत्र उद्धृतः भाष्यकारेण, यस्तु प्रयुङ्क्ते कुशलो विशेषे शब्दान् यथावत् व्यवहारकाले सोऽनन्तमाप्नोति जयं परत्र वाग्योगविदुष्यति चापशब्दैः। तर्हि वाग्योगवित् नाम यः वाग्विगर्हितं शब्दनिचयमपि जानीते, अपि च वाचं जानीते, पुनः तस्य योगं करोति। वाचा योगः वाग्योगः, वाचोगः वाग्योगः, वाक् ज्ञानपूर्वको वा योगः वाग्योगः। एषस्तु एकस्तु वाग्योगः वर्तते सभिन्नः, यथा तत्र पश्यन्ति पर्यन्तं मध्यमा पर्यन्तं तत् योगशास्त्रे भवति, सोमानन्दादयः वदन्ति। परन्तु अत्र भाषिकपक्षे तत्र यः वाग्योगवित् तस्य सम्यक् उक्तं यः वैयाकरणः, यतोहि विना व्याकरणम् अस्माकं बोधः स्पष्टो न भवति। वयं यथा आदौ पतञ्जलिः बहु सम्यक् वदति, वेदान्नो वैदिकाः शब्दाः सिद्धा लोकाच्च लौकिकाः। एवं भवन्ति अस्माकं देशे, मयापि केचन बाल्ये दृष्टाः, ते ब्रिटिश् शर्करा उद्योगे कार्यं कुर्वन्ति स्म। किञ्चिदपि ततः यः भवति मैनेजर् सः आङ्ग्लभाषां वदति स्म। तर्हि एते आगत्य स्वग्रामेषु आङ्ग्लभाषामपि वदन्ति स्म, जनान् दर्शयितुं यद् अहम् आङ्ग्लं जानामि। परन्तु तेषाम् आङ्ग्लव्याकरणज्ञानपूर्वकम् आङ्ग्लज्ञानं नासीत्। एवञ्च यः खलु अस्माभिः वेदपाठिनः दृष्टाः, इदानीमपि जनाः सन्ति ये चतुरोऽपि वेदान् मुखस्थीकृत्य तिष्ठन्ति, परन्तु तेषु भाषाज्ञानं नास्ति, शब्दसंयमः नास्ति। परन्तु ते यतोहि वेदान् जानन्ति, एवं च शिष्टपुरुषान् व्यवहरतः पश्यन्ति शृण्वन्ति, तेपि तत् किं ताम् आकृतिम् अनुसृत्य तथैव ते वदन्ति, तथैव ते वदन्ति। तर्हि तथा सति तत्र धर्मः न भवति। धर्मः न भवति इति ईषत्तु भवति, अधर्मो नामापि ईषद्धर्मः इति बोद्धव्यम्। तत्र नयः षडर्थाः भवन्ति। तर्हि बहु भाषाचिन्तने बहु गभीरतया एष विषयः अन्यभाषाभिः अपि, अन्यभाषासम्बद्धाः जनाः अपि भाष्यकारतः किञ्चित् अपूर्वं सङ्केतं ग्रहीतुं शक्नुवन्ति। अहं चिन्तयामि संसारे कस्यामपि भाषायां भाषाचिन्तनम् एतावत् नास्ति यावत् भाषाचिन्तनं संस्कृते वर्तते। यदि षडङ्गानि अस्माकं भवन्ति, चत्वारि अङ्गानि केवलं भाषां चिन्तयितुं, शिक्षा च निरुक्तं च व्याकरणं च अन्यत् किं छन्दश्च इति चत्वारि वेदाङ्गानि भाषासम्बद्धानि। एवं संसारे कुत्रापि भाषायाः परिकराः द्रष्टुं न शक्यते। तथा संस्कृतभाषा वर्तते। तर्हि अत्र ये विषयाः वर्णिताः बहु शोभनाः। छात्राः पृच्छन्तु, डॉक्टर प्रियंका न पृष्टवती। डॉक्टर प्रियंका उत्तमा वर्तते, अहं जाने। तत्र जम्मू विश्वविद्यालये बहु शोभनं तत्र अस्माकं डॉक्टर प्रतिभा पुरन्दी महोदयाः अन्ये सर्वे सन्ति। एके तत्र नेपालं गताः, तैः अपि सम्पर्कः वर्तते।
तर्हि तत्र किं भवति, यदा काचन चर्चा भवति वयं तत्र मनसि कामपि जिज्ञासाम् आकलयेम। चर्चाद्वारा एवं भाष्यकाराः कथं कथं विषयान् ते एवं कदाचित् पूर्वपक्षं स्थापयन्ति यथा ते अत्यन्तं विरुद्धाः सूत्रकारस्य, परन्तु तथा भक्तः सूत्रकारस्य न कोऽपि भवितुं शक्नोति यथा खलु पतञ्जलिः। पुनः यत्र कुत्रापि वाक्यकारः तत्र प्रश्नान् उत्थापयति अथवा कुत्रापि किञ्चित् अंशतया परिवर्तनं करोति, तत्रापि बहुविद्य तस्य समाधानमपि प्रयच्छति भाष्यकारः। तस्मादेव महाभाष्यमिति सम्यक् उक्तं। महाभाष्यं तु अम्बुधिः वर्तते, अपि च सर्वेषु भाष्येषु अस्माकं सूत्रभाष्येषु महत्तमस्थानं महाभाष्यस्य। तत्र महान् भावोऽपि वर्तते, अर्थगाम्भीर्यं वर्तते। पुनः तत्र यथा वयं वादभाषु कुर्मः तथैव डॉक्टर रामचंद्र महोदयेन बहु सम्यक् उक्तं। बहुषु स्थलेषु अस्मिन्नपि वादप्रसङ्गे न ज्ञातुं शक्यते स्पष्टतया कुत्र पूर्वपक्षः कुत्र नाम उत्तरपक्षः। तथा इदानीं सामान्यपुस्तकेषु भवति शङ्का समाधानम् इति विवरणं क्रियते, परन्तु तस्मिन् समये तु तथा अन्यविषयेपि उक्तवन्तः। एकस्मिन् दिने एतावत् पाठ्यते स्म, तथा मेधा आसीत् बुद्धिह्रासः भवति, क्रमशः निरुक्तकारः वदति। तर्हि तस्य यदा अहं पश्यामि तथा जनाः यदा वादं कुर्वन्ति तथा तत्र द्रष्टुं शक्यते प्रवृत्तिः। ते प्रश्नाः कदाचित् सामान्यरीत्या भवन्ति, परन्तु विशेषार्थं प्रतिपादयन्ति। तर्हि एते विषयाः अस्माभिः ज्ञातव्याः। अत्र अन्ये ये सन्ति तत्र डॉक्टर यतीन्द्रः वर्तते। अन्य भाषा में भी हम कर सकते हैं, इंग्लिश में भी, हिंदी में भी, क्योंकि हमारे तो गंगा जमुना सरस्वती है। सरस्वती संस्कृत भाषा है, तो उसके लिए अभी प्रयोग हो रहा है कि उसको कैसे बाहर लाया जाए। और जो है वह गंगा है और जो अंग्रेजी है वो यमुना है। वैसे गंगा यमुना सरस्वती उत्तर भारत में ये तीनों बहती हैं, और संस्कृत लोगों में तो उत्तर भारत में खासकर ये तीनों अवश्य बहती हैं। ये तीनों दक्षिण भारत के संस्कृत राज्यों में भी बहती हैं, साथ में उनकी अपनी मातृभाषाएं। तो अभी कोई चर्चा हम सब लोग कर सकते हैं। ओ हाँ, रवि दत्त। ओम। अत्र ये अन्ये प्रष्टारः ये प्रष्टुं शक्नुवन्ति। अत्र लिखित्वापि भवन्तः पुनः अन्म्यूट् कृत्वा भवन्तः प्रष्टुं शक्नुवन्ति। ओम, चर्चायै स्वागतमस्ति भवताम्। ओम। गुरवः प्रश्नः नास्ति मन्ये। अस्तु। तर्हि
तत् आचार्य विभाजी हैं, हाँ वो धन्यवाद करेंगे। ओम। अत्र विनिवेद्यन्ते आचार्य विभाग्रवाल जी, डॉक्टर विभाग्रवाल जी, कृपया धन्यवाद ज्ञापनेन अस्य कार्यक्रमस्य भवन्तः अत्र समापनं कुर्वन्तु इति निवेदनं। डॉक्टर विभा अग्रवाल जी। ओम। क्षमतां गुरवः, मन्ये तत्र ध्वनिः अतः न ध्वनिः गच्छति नास्ति इति। न। ओम। अस्तु, अयं विषयः बहु शोभनः, यतोहि एते तत्र स्वधीताः व्याकरणशास्त्रे। तर्हि पाणिनीयव्याकरणं संसारस्य सर्वभाषाणां कृते सामान्यं व्याकरणं। पुनः देहलीदीपन्यायेन कथम् असौ व्याकरणं तावत् वेदानपि बिभर्ति, अग्रे लोकानपि बिभर्ति। पुनः यानि व्याकरणानि परतः रचितानि, यथा स्वयं रामचन्द्रमहोदयाः तत्र कार्यं कृतवन्तः सरस्वती कण्ठाभरणे, तर्हि तेष्वपि व्याकरणेषु पाणिनिव्याकरणस्यैव स्वरः प्रतिबिम्बितो भवति। कदाचित् तत्रापि एवं लाघवं द्रष्टुं न शक्यते। तस्मात् लाघवदृष्ट्या अपि च सर्वतोग्राहिता दृष्ट्या विश्वस्य भाषाविज्ञानजगति पाणिनेः नाम मुनित्रयं नाम पाणिनीयपरम्परायाः नाम सर्वत्र जो घोष्यते। भारतेपि केरलेभ्यः कश्मीरे तु पाणिनिः ऋषिरिति मन्यते। तर्हि एषः विषयः ज्ञाने धर्मः उत प्रयोगे। अद्यते तु यथा वयं कार्यं कुर्मः, कार्यकर्तारः संस्कृतभारत्याः कृते न केवलं संस्कृतं वयं जानीयाम, परन्तु वयं संस्कृतभाषायाः प्रयोगमपि कुर्याम। एवं तु संस्कृतं ज्ञात्वा अन्यभाषासु वयं प्रयोगं कुर्मः, तत्रापि आंशिकधर्मः भवति एव। कोऽपि संस्कृतं ज्ञात्वा व्याकरणमपि ज्ञात्वा आङ्ग्लभाषायां कार्यं करोति, हिन्दीभाषायां वा तेलुगुभाषायां वा कार्यं करोति, तस्यापि धर्मः न भवति इति न, परन्तु अंशतः धर्मः भवति। परन्तु तद् व्याकरणपूर्वकम् एवञ्च तुलनया अपशब्दज्ञानपूर्वकमपि, यथा पतञ्जलिः वदति उदाहरणेषु तथैव। यदि कश्चन अर्थात् अखिल तेन सह अखिलं भाषा जगत् ज्ञात्वा यदा संस्कृतं प्रयुङ्क्ते, एवं कदाचित् वैदिक ऋषिः अपि आसीत् तथा ध्वनितः भवति ऋग्वेदादिषु। तथा यदि वयं क्रियते तर्हि महान् लाभः भवति। तदपि वेदाः एकत्र भट्टियर्यपि वदति वाक्यपदीये, प्रज्ञा विवेकं लभते भिन्नैरागमदर्शनैः यद्वा शक्यमुन्नेतुं स्वतर्कमनुधावता। तर्हि तत्र भिन्नैरागमदर्शनैः आगमशब्दस्य भट्टियरि विचारे एकः अर्थः भवति व्यवहारः, भाषाव्यवहारः। अर्थात् भाषायाः यादृशः व्यवहाराः सन्ति तेषामपि अस्माकं परिज्ञानम् अपेक्षितं। कस्मिन् सन्दर्भे कः शब्दः कथं व्यवहृतः, कम् अर्थं ददाति, तत्सर्वमपि वयं ज्ञातुं प्रभवामः। इदानीम् एकः बृहत् कोशः निर्मीयते पुण्यपत्तने, डिक्शनरी ऑफ संस्कृत एंड हिस्टोरिकल प्रिंसिपल्स। अर्थात् कथम् एकस्य शब्दस्य शनैः शनैः अर्थपरिवर्तनम् अजायत, पुनः
संस्कृतभाषायामेव पुनः पुराणपर्यन्तम् इदानीन्तनकालपर्यन्तं तस्यं तस्य शब्दस्य नाना अर्थाः सम्पन्नाः, किञ्चित् रूपभेदोऽपि जातः। एतत् सर्वस्य विषये तत्र कोशनिर्माणं प्रचलति, तेन हिस्टोरिकल् लिङ्ग्विस्टिक्स् इति उच्यते, तस्मिन् विषये तस्य बहु महत्त्वं वर्तते। तर्हि तत्र एषा तदेव तत्र वेदेषु अपि अयमेव विषयः कथं तत्र परिष्कृतः। सा भाषा वेदकालादारभ्य इदानीं यावत् सा सततं व्याक्रियमाणा, परिष्क्रियमाणा, व्यवह्रियमाणा, एवम् अखण्डान्तकाले सा भाषा प्रचलति। तर्हि दैवीं वाचम् अजनयन्त देवाः, अथवा उच्यते न तत्र अनादिनिधना नित्या वागुत्सृष्टा स्वयंभुवा आदौ वेदमयी साक्षात् यतः सर्वाः प्रवृत्तयः। भट्टिरेपि समर्थयति पृथक् संस्थाश्च निर्ममे वेदेभ्य एव गृहीत्वा गृहीत्वा ग्राहं ग्राहं सर्वाः संस्थाः नाम चतुर्दश विद्याः अष्टादश विद्याः अनंत विद्याः परिकल्पिताः। विद्याश्च कलाश्च 32 विद्याः 64 कलाः सर्वाः भाषामय्यः। सा भाषा कुतः आगता? अस्माकं वेदेभ्यः, पुनः व्याकरणमाध्यमेन, वेदांगानां माध्यमेन। तर्हि तथा वयं चेत् परिचयं कुर्मः तर्हि संस्कृतभाषायाः अन्यभाषाणां परिज्ञानाय अपि महान् महत्त्वं वर्तते। यतोहि यः संस्कृतं जानाति स अन्यभाषासु परिश्रमं कर्तुं तस्य सारल्यं भवति, अपि च तस्य अधिकं किमपि विशिष्टप्रतिपत्तिः भवति। यः संस्कृतं न जानाति अन्यत्र श्राम्यति, यथा उच्यते खलु यो नधीत्य द्विजो वेदान् अन्यत्र कुरुते समं स जीवन्नेव शूद्रत्वम् आशु गच्छति सान्वयः। अत्र शूद्रशब्दस्य प्रयोगेण अहं सन्तुष्टः नास्मि, अहं तत्र म्लेच्छ शब्दं प्रयोक्तुम् इच्छामि। तस्मात् मम तु मतिः वर्तते तत्र अस्मात् अहम् एकं वाक्यं तत्र लिखितवान्, स्त्रीशूद्रौ नाधीयेतां, मया लिखितं स्त्रीशूद्रौ कथम् अधीयेतां। न केवलं स्त्रीशूद्रौ, म्लेच्छा अपि कथं नाम अधीयन्ताम्। अन्यथा कृण्वन्तो विश्वमार्यम् एतद्देश प्रसूतस्य सकाशाग्रजन्मनः इति कदा भविष्यति? यदा वयं म्लेच्छानपि संस्कृतज्ञानं करिष्यामः, वेदज्ञानं करिष्यामः, तदानीमेव विश्वस्मिन् विश्वे सामरस्यं भविष्यति। यतोहि ये सखायः न भविष्यन्ति, समानज्ञानवन्तः न भविष्यन्ति, तेषां पुनः परस्परं कथं तत्र प्रीतिः भविष्यति, स्नेहः भविष्यति। तस्मात् कृण्वन्तो विश्वमार्यम्, अर्थात् तत्र सदा सर्वदा वयं विश्वं तत्र आर्यं कर्तुं वयं सर्वदा प्रवर्तमाना स्मः। तर्हि एतैः शब्दैः तत्र आचार्य रामचन्द्र महोदयानां वयं सर्वे हृदयतः अस्माकं संस्कृतपाली प्राकृत विभागपक्षतः तत्र गुरुवर्य भट्टाचार्य संस्कृतशोध परिषत् पक्षतः सभापक्षतः धन्यवादान् वितरामः। बहुशोभनम्। इदानीं रविदत्तः कल्याणमन्त्रेण समापयति। ओम सर्वेषां धन्यवादः। पूर्णमादाय पूर्णमेवावशिष्यते। शांति शांति। नमः।